हरिः ओं श्रीगुरुभ्यो नमः। महापेरियवा शरणं। सुन्दरकाण्डं द्वितीयः सर्गः निशागमप्रतीक्षा वर्सेस् 41-50। न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न वृथा भवेत् मयि दृष्टे तु रक्षोभिः रामस्य विदितात्मनः भवेद्व्यर्थमिदं कार्यं रावणानर्थमिच्छतः न हि शक्यं क्वचित् स्थातुम् अविज्ञातेन राक्षसैः अपि राक्षसरूपेण किमुतान्येन केनचित् वायुरप्यत्र नाज्ञातः चरेदिति मतिर्मम न ह्यस्त्यविदितं किञ्चिद् राक्षसानां बलीयसाम् इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशमुपयास्यामि भर्तुरर्थश्च हीयते तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः लङ्कामधिपतिष्यामि राघवस्यार्थसिद्धये रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदां विचिन्वन् भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् इति सञ्चिन्त्य हनुमान् सूर्यस्यास्तमयं कपिः आचकाङ्क्षे तदा वीरो वैदेह्यादर्शनोत्सुकः सूर्ये चास्तं गते रात्रौ देहं संक्षिप्य मारुतिः वृषदंशकमात्रः सन् बभूवाद्भुतदर्शनः प्रदोषकाले हनुमान् तूर्णमुत्प्लुत्य वीर्यवान् प्रविवेश पुरीं रम्यां सुविभक्तमहापथाम्